Harihi Om Shri Gurubhyo Namaha. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaaya. Simple meaning of Dashakam 58, Sloka 10. Then came the beautiful spring season. The streams were filled with clear water, just like the pure minds of your devotees. O Lord of Guruvayur, you spent this season happily wandering in the forest, enjoying nature and letting the cattle graze in the lush green fields. O Lord, please bless me with the good health. தசகம் 58 ஸ்லோகம் 10 எளிய அர்த்தம். பிறகு அழகிய வசந்த காலம் வந்தது. அதன் ஓடைகளில் தெளிந்த நீர் நிறைந்தது. அது உன் பக்தர்களின் தூய மனதைப் போல் இருந்தது. ஓ குருவாயூரப்பா, நீ இந்த பருவத்தில் காடுகளில் மகிழ்ச்சியுடன் சுற்றித் திரிந்தாய். இயற்கையை அனுபவித்தாய். மழைத்தாவரங்களில் மாடுகளை மேய்த்தாய். ஓ இறைவா, எனக்கும் நல்ல ஆரோக்கியம் அருள் புரிவாயாக. श्रीमन्नारायणीयं दशकं 58 श्लोका 10 अथ शरदम् उपेताम् अथ शरदम् उपेताम् अथ शरदमुपेताम् अथ शरदमुपेताम् अथ शरदमुपेताम् तां भवत् भक्तचेतः तां भवत् भक्तचेतः तां भवत् भक्तचेतः तां भवद्भक्तचेतः तां भवद्भक्तचेतः अथ शरदमुपेतां तां भवद्भक्तचेतः अथ शरदमुपेतां तां भवद्भक्तचेतः अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां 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 मानयन् काननेषु मानयन् काननेषु मानयन् काननेषु विमलसलिलपूरां मानयन् काननेषु विमलसलिलपूरां मानयन् काननेषु विमलसलिलपूरां मानयन् काननेषु अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु तृणम् अमलवनान्ते तृणम् अमलवनान्ते तृणममलवनान्ते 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 चारु सञ्चारयन् गाः चारु सञ्चारयन् गाः चारु सञ्चारयन् गाः तृणममलवनान्ते चारु सञ्चारयन् गाः तृणममलवनान्ते चारु सञ्चारयन् गाः तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते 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 त्वं देहि मे देहसौख्यं त्वं देहि मे देहसौख्यं त्वं देहि मे देहसौख्यं पवनपुरपते त्वं देहि मे देहसौख्यं पवनपुरपते त्वं देहि मे देहसौख्यं पवनपुरपते त्वं देहि मे देहसौख्यं तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यं तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यं तृणममलवनान्ते
चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम् अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम् अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम् अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम् अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम् अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम् अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम्